प्रिय प्रेक्षकाः, अत्र त्रिग्रहयोगानाम् अत्र त्रयाणां ग्रहाणां योगः एव वयं चर्चां कुर्मः। अत्र त्रिग्रहयोगे योगकर्तारः आदित्यः, गुरुः, शुक्रश्च भवति। तेषां योगे योगजातः कीदृशः जायते, अस्य शुभफलानि कानि भवन्ति इति चर्चामेव वयमत्र कुर्मः। प्रथमः अहं योगः पठामि। दुर्बलचक्षु शूरप्राज्ञो निःस्वस्थ भूपते सजीवः परकार्यरतो नित्यं भास्करगुरुभार्गवैः सहितः। एतैः ग्रहैः सहितः भास्करगुरुभार्गवैः सहितः सूर्य गुरु भार्गवैः भृगोः पुत्रः भार्गवः शुक्रः तैः सहितः योगयुक्तः जनः कीदृशः भवति? सः दुर्बलचक्षुः भवति। सः नेत्ररोगी भवति इत्यर्थः। दुर्बले चक्षुषी यस्य सः दुर्बलचक्षुः सः नयनरोगयुक्तः भवति इत्यर्थः। सः पुनः शूरः भवति, सः पराक्रमशीलः भवति। पुनः सः निस्वः भवति, निर्गतं स्वं यस्य सः निस्वः सः अकिञ्चनः भवति इत्यर्थः। धनरहितः भवति, सः प्राज्ञः भवति। ईदृशानि दोषानि अस्य व्यक्तेः सन्ति, तथापि सः प्राज्ञः भवति। प्राज्ञः इत्यस्य ज्योतिषे संस्कृते पण्डितः इत्यर्थः। प्राज्ञः पण्डितः, प्रज्ञायुक्तः भवति। पुनः सः भूपतेः सजीवः भवति, सः मन्त्री भवति। प्राज्ञत्वेन स्य मन्त्रित्वं जनयति, सः मन्त्रोपदेशी भवति, सजीवः भवति अस्य। अतः सः यद्यपि योग आरम्भे अस्य योगस्य दुर्बलता एव आचार्येण सूचिता अस्ति, तथापि सः प्राज्ञः। तद्वारा सः राज्ञः मुख्य उपदेशी इति रूपेण अस्य सदसि शोभितुं शक्यते इत्यर्थः। सः नित्यं परकार्यरतः भवति, सः सदा परेषां कार्ये रतः तत्परः भवति। पूर्वं च दिग्रहयोगे सूर्यगुरोः योगे तत्र क्रूरं वाक्पतिना अन्यकार्यनिरतम् इति दिग्रहयोगफलं सूचितवान् आचार्यः। अन्यकार्यनिरतः अन्येषां कार्ये रतः अस्ति, स्वस्य कार्यं विहाय सः अन्येषां कार्ये व्यावृतः भवति। सः सार्वजनिककार्येषु व्यावृतश्चेत् ग्रामसभा अध्यक्षः अथवा ग्रामसभा अङ्गः योगजातः परेणां जनेषां कृते अस्य सेवनरूपेण सः समयं नयति इत्यर्थः। अतः सः अन्यकार्यनिरतः भवति इत्यर्थः। ईदृश योग फलमेव सूर्यगुरुशुक्राणां त्रिग्रहयोगे फलं जनयति। धन्यवादः।